श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं पञ्चत्रिंशः सर्गः। कालविलम्बे हेतून् प्रदर्श्य सुग्रीवाय क्रुद्धं लक्ष्मणं सान्त्वयन्ति तारा स्थिरो भव सर्वं ते सेत्स्यति इति प्रार्थयते। तथा ब्रुवाणं सौमित्रिं प्रदीप्तमिव तेजसा अब्रवीन् लक्ष्मणं तारा ताराधिपनिभानना नैवं लक्ष्मण वक्तव्यो नायं परुषमर्हति। हरिनामीश्वर श्रोतुं तव वक्ता विशेषतः वक्त्वात् विशेषतः नैवा कृतज्ञः सुग्रीवो न शठो नापि दारुणः नैवा नृतकतो वीर न जिह्वाश्च कपीश्वरः। उपकारं कृतं वीरो नाप्ययं विस्मृतः कपिः रामेण वीर सुग्रीवो यदन्यैर्दुष्करं रणे रामप्रसादात् कीर्तिं च कपिराज्यं च शाश्वतं प्राप्तवानिह सुग्रीवो रमां मां रुमां मां च परन्तप। सुदुःखशयितः पूर्वं प्राप्येदं सुखमुत्तमं प्राप्तकालं न जानीते विश्वामित्रो यथा मुनिः। घृताच्यां किल संसक्तो दशवर्षाणि लक्ष्मण अहो मन्यत धर्मात्मा विश्वामित्रो महामुनिः। स हि प्राप्तं न जानीते कालं कालविदाम्बरः विश्वामित्रो महातेजः किं पुनर्यः पृथग्जनः। देहधर्मगतस्यास्य परिश्रान्तस्य लक्ष्मण अवितृप्तस्य कामेषु राम क्षन्तुमिहार्हति। न च रोषवशं तात गन्तुमर्हसि लक्ष्मण निश्चयार्थमविज्ञाय सहसा प्राकृते यथा सत्त्वयुक्ता हि पुरुषात् त्वद्विदा पुरुषशभ अविमृश्य न रोषस्य सहसा यान्ति वश्यतां। प्रसादये त्वां धर्मज्ञ सुग्रीवार्थं समाहिता महान् रोषसमृत्तन् समुत्पन्नः संरभ्यस्त्यज्यतामयं रुमां मां छाङ्गदं राज्यं धनधान्य पशूनि च रामप्रियार्थं सुग्रीवस्त्यजेदिति रामतिर्मम। समानेष्यति सुग्रीवः सीतया सह राघवं शशाङ्कमिव रोहिण्या हत्वा तं राक्षसाधमम्। शतकोटिसहस्राणि लङ्कायां किल रक्षसाम् आयुतानि च षट्त्रिंशात् सहस्राणि शतानि च अहत्वा तां षद् दुर्दर्शान् राक्षसान् कामरूपिणः। अशक्यं रावणं हन्तुं येन सा मैथिली हृता तेन शक्या रणे हन्तुम् असहायेन लक्ष्मणं रावण क्रूरकर्मा च सुग्रीवेण विशेषतः। एवमाख्यातवान् वाली स ह्यभिज्ञो हरीश्वरः। आगमस्तु न मे व्यक्तः श्रावातस्य ब्रवीम्यहम्। तत्सहाय निमित्तं हि प्रेषिता हरिपुङ्गवाः आनेतुं वानरान् युद्धे सुबहून् हरिपुङ्गवान् तांश प्रतीक्षमानोऽयं विक्रान्तान् सुमहाबलान्। राघवस्यार्थसिद्ध्यर्थं न नित्ति निर्याति हरीश्वरः। कृता सुसंस्था सौमित्रे सुग्रीवेण पुरा यथा अद्यतैर्वानरैः सर्वैरागत् आगन्तव्यं महाबलैः। वृषकोटिसहस्राणि गोलाङ्गूलशतानि च अद्य त्वामुपयास्तयन्ति जहि कोपमरिन्दम। कोट्यानेकास्तु काकुत्स्थ कपीनां दीप्त तेजसां तव हि मुखमिदं निरीक्ष्य कोपात् क्षतज्जसमे नयने निरीक्षमानाः। हरिवरवनिता न यान्ति शान्तिं प्रथमभयस्य हि शङ्किता स्म सर्वाः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे पञ्चत्रिंशः सर्गः।